ॐ गणानां त्वा गणपतिगुं भावामहे कविं कवीनामुपमस्रवस्त्रमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतानः शृण्वन्नोतिभिः सीदसादनम्। ॐ श्रीमहागणाधिपतये नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। श्रीमात्रे नमः। ॐ नमः शिवाय। श्रीललिता त्रिशति स्तोत्ररत्नम्। सकुङ्कुमविलेपना अलिकचुम्बिकस्तूरिकां समन्दहसिते क्षणां सचरचापपाशाङ्कुशाम् अशेषजनमोहिनी अरुणमाल्यभूषाम्बरां जपाकुसुमभासुरां जपविदौ स्मरे अम्बिकाम्। अस्य श्री ललिता त्रिशति स्तोत्र महामन्त्रस्य भगवान् हयग्रीव ऋषिः, अनुष्टुप् छन्दः, श्रीललिता परमेश्वरी देवता, ऐं बीजं, क्लीं शक्तिः, सौकीलकं, मम चतुर्विधफलपुरुषार्थसिद्ध्यर्थे जपे विनियोगः। ध्यानम् अतिमधुरचापहस्ताम् अपरिमितमोदबाणसौभाग्याम् अरुणामतिशयकरुणाम् अभिनवकुलसुन्दरीं वन्दे। ॐ श्रीहयग्रीव उवाच। ककाररूपा कल्याणी कल्याणगुणशालिनी कल्याणशैलनिलया कमनीया कलावती कमलाक्षी कल्मषग्नि करुणामृतसागरा कदम्बकाननावासा कदम्बकुसुमप्रिया कन्दर्पविद्या कन्दर्पजनकापाङ्गवीक्षणा कर्पूरवीटिसौरभ्यकल्लोलितककुप्तटा कलिदोषहरा खञ्जलोचना कम्रविग्रहा कर्मादिसाक्षिणी कारयित्री कर्मफलप्रदा एकाररूपा चैकाक्षा एका अनेकाक्ष आकृति एतत्त्वदित्यनिर्देश्या चैकानन्दचिदाकृति एवमित्यागमाबोध्या चैकभक्तिमदर्चिता एकाग्रचित्तनिर्ध्याता चैषणारहिता धृता एला सुगन्धिचिकुरा चैनः कूटविनाशिनी एकभोगचैकरसा चैकैश्वर्यप्रदायिनी एकातपत्रसाम्राज्यपदा चैकान्तपूजिता एदमानप्रभा चैजधनेश जगदीश्वरी एकवीरादिसंसेव्या चैका प्राभवशालिनी। ईकाररूपा ईशित्री ईप्सितार्थप्रदायिनी ईदृगृत्वविनिर्देश्या चेश्वरत्वविधायिनी ईशानादिब्रह्ममयी ईशत्वादष्टसिद्धिदा ईक्षत्रीक्षण स्पष्टाण्डकोटि ईश्वरवल्लभा ईडिता चेश्वरार्धाङ्गशरीरा ईशादिदेवता ईश्वरप्रेरणकरी ईशताण्डवसाक्षिणी ईश्वरोत्सङ्गनिलया इति बाधविनाशिनी ईह विरिता ईशशक्ति इति स्मितासना। लकाररूपा ललिता लक्ष्मी वाणी निषेविता लाकिनी ललनारूपा लसद्धाडिमपाटला ललन्तिका लसत्फला ललाटनयनार्चिता लक्षणोज्ज्वलदिव्याङ्गी लक्षकोट्यङ्गनायिका लक्ष्यार्धा लक्षणागम्या लब्धकामा लतातनुः ललामराजदलिका लम्बमुक्ता लताञ्चिता लम्बोदरप्रसूर्लभ्या लज्जाढ्यालयवर्जिता। ह्रीङ्काररूपा ह्रीङ्कारनिलया ह्रीं पदप्रिया ह्रीङ्कारबीजा ह्रीङ्कारमन्त्रा ह्रीङ्कारलक्षणा। ह्रीङ्कार जप सुप्रीता ह्रीं मति ह्रीं विभूषणा ह्रीं शीला ह्रीं पदाराध्या ह्रीं गर्भा ह्रीं पदाभिधा ह्रीङ्कारवाच्या ह्रीङ्कारपूज्या ह्रीङ्कारपीठिका ह्रीङ्कारवेद्या ह्रीङ्कारचिन्त्या ह्रीं ह्रीं शरीरिणी। अकाररूपा हलधृत्पूजिता हरिनेक्षणा हरप्रिया हराराध्या हरिब्रह्मेन्द्रसेविता हयारूढा सेविताङ्घ्री अयमेधसमर्चिता हर्यक्षवाहना हंसवाहना अतदानवा अत्यादिपापशमनी हरिदश्वादिसेविता अस्ति कुम्भुत्तुङ्गकुचा अस्ति कृत्तिप्रियाङ्गना हरिद्रा कुङ्कुमादिग्धा हर्षमर्धा मदार्चिता हरिकेशसखी हादिविद्या हालामदालस। सकाररूपा सर्वज्ञा सर्वेशी सर्वमङ्गला सर्वकर्त्री सर्वधात्री सर्वहन्त्री सनातनी सर्वानवाद्या सर्वाङ्गसुन्दरी सर्वसाक्षिणी सर्वात्मिका सर्वसौख्यदात्री सर्वविमोहिनी सर्वाधारा सर्वगता सर्वावगुणवर्जिता सर्वारुणा सर्वमाता सर्वाभरणभूषिता। ककारार्धा कालहन्त्री कामेशी कामितार्थदा कामसञ्जीवनी कल्या कठिनस्तनमण्डला करभोरुः कलानादमुखी कचजिताम्बुजा कटाक्षसन्धि करुणा कपाली प्राणनायिका कारुण्यविग्रहा कान्ता कान्ती दुतजपावली कलालापा कम्बुकण्ठी करनिर्जितपल्लवा कल्पवल्ली समभुजा कस्तूरी तिलकोज्ज्वला। हकारार्धां सगति हाटकाभरणोज्ज्वला हारहारी कुचभोगा हाकिनी हल्यवर्जिता हरित्पति समाराध्या हठात्कार हतासुरा हर्षप्रदा हविरो भक्ति हार्दसन्तपमापः हल्ली हालस्य सन्तुष्टा हंसमन्त्रार्धरूपिणी हानोपादानविनिर्मुक्ता हर्षिणी हरिसोदरी आहाउहु मुखस्तुत्या हानिवृद्धिविवर्जिता। हय्यङ्गवीणा हृदया हरिकोपरुणाङ्कुशा लकारार्धा लता पूज्या लयस्थित उद्भवेश्वरी लास्यदर्शनसन्तुष्टा लाभा लाभविवर्जिता लङ्गेत्यराज्ञा लावण्यशालिनी लघुसिद्धिदा लाक्षारससवर्णाभा लक्ष्मणाग्रजपूजिता लभ्येतरा लब्धशक्ति सुलभा लाङ्गलायुधा लग्नचामरहस्तश्री शारदा परिवीजिता लज्जापदसमाराध्या लम्पटा लकुलेश्वरी लब्धमाना लब्धरसा लब्धसम्पत्समुन्नति। ह्रीङ्कारिणी ह्रीङ्कारादि ह्रीं मध्या ह्रीं शिखामणि ह्रीङ्कारकुण्डाग्निशिखा ह्रीङ्कारशशिचन्द्रिका ह्रीङ्कारभास्कररुचि ह्रीङ्कारबोधचञ्चला ह्रीङ्कारकन्दां कुरिता लीङ्कारैकपरायणा ह्रीङ्कारदीर्घिका हंसी ह्रीङ्कारोद्यानकेकिनी ह्रीङ्कारारण्यहरिणी ह्रीङ्कारावारवल्लरी ह्रीङ्कारपञ्जरशुकी ह्रीङ्काराङ्गनदीपिका ह्रीङ्कारकन्दरासिंही ह्रीङ्कारभुजभुङ्गिका ह्रीङ्कारसुमनो माध्वी ह्रीङ्कारतरुशारिका। सकाराख्या समरसा सकलोत्तमसंस्तुता सर्ववेदान्ततात्पर्यभूमि सदसदाश्रया सकला सच्चिदानन्दा साध्वी सद्गतिदायिनी सनकादिमुनिध्येया सदाशिवकुटुम्बिनी सकलाधिष्ठानरूपा सत्त्वरूपा समाकृति सर्वप्रपञ्चनिर्मात्री समानाधिकवर्जिता सर्वोत्तुङ्गा सङ्गहीना सद्गुणा सकलेष्टदा। ककारिणी काव्यलोला कामेश्वर मनोहरा कामेश्वर प्राणनाडी कामेश्वर उत्संगवाहिनी कामेश्वरालिंगितांगी कामेश्वर सुखप्रदा कामेश्वर प्रणयिनी कामेश्वर विलासिनी कामेश्वरस्तपः सिद्धि कामेश्वर मनः प्रिया कामेश्वर प्राणनादा कामेश्वर विमोहिनी कामेश्वर ब्रह्म विद्या कामेश्वर गृहेश्वरी कामेश्वर आह्लादकरी कामेश्वर महेश्वरी कामेश्वरी कामकोटि निलया कांक्षितार्थदा। लकारिणी लब्धरूपा लब्धधीरा लब्धवाञ्छिता लब्धपापमनोदूरा लब्धाहङ्कारदुर्गमा लब्धशक्ति लब्धदेहा लब्धैश्वर्यसमुन्नति लब्धबुद्धि लब्धलीला लब्धयौवनशालिनी लब्धातिशया सर्वाङ्गसौन्दर्यलब्धविग्रह लब्धरागलब्धगति लब्धनानागमस्थिति लब्धभोगा लब्धसुखा लब्धहर्षादिपूजिता। ह्रीङ्कारमूर्ति ह्रीङ्कारसौधशृङ्गकपोतिका ह्रीङ्कारदुग्धाब्धिसुधा ह्रीङ्कारकमलेन्दिरा ह्रीङ्कारमणिदीपार्ची ह्रीङ्कारतरुशारिका ह्रीङ्कारपेटकमणि ह्रीङ्कारादर्शबिम्बिका ह्रीङ्कारकोशाशीलता ह्रीङ्कार आस्थाननर्तकी ह्रीङ्कारशुक्तिका मुक्तामणि ह्रीङ्कारबोधिता ह्रीङ्कारमयसौवर्णस्तम्भविद्रुमपुत्रिका ह्रीङ्कारवेदोपनिषत् ह्रीङ्काराद्वारदक्षिणा ह्रीङ्कारनन्दनारामा नवकल्पकवल्लरी ह्रीङ्कारहिमवद्गङ्गा ह्रीङ्कारार्णवकौस्तुभा ह्रीङ्कारमन्त्रसर्वस्वा ह्रीङ्कारपरसौख्यदा। ॐ कैला ह्रीं असकहला ह्रीं सकला ह्रीं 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 कैला ह्रीं असकहला ह्रीं सकला ह्रीं। ॐ नमः शिवाय। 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 सर्वमंगल एतत् सर्वं श्रीमातचरणार्पणमस्तु। लोका समस्ता सुखिनो भवन्तु। सर्वे जना सुखिनो भवन्तु। सर्वमंगल।